श्रीमद् वाल्मीकिरामायणं युद्धकाण्डम् एकविंशाधिकशततमः सर्गः। ताम्रात्रिमुषितं रामं सुखोदितमरिन्दमम् अब्रवीत् प्राञ्जलिर्वाक्यं जयं पृष्ट्वा विभीषण। स्नानानि चाङ्गरागाणि वस्त्राण्याभरणानि च चन्दनानि च माल्यानि दिव्यानि विविधानि च अलङ्कारविदश्चैता नार्यः पद्मनिवेक्षणाः उपस्थितास्ता त्वां विधिवत् स्नापयिष्यन्ति राघव। एवमुक्तस्तु काकुत्स्थः प्रत्युवाच विभीषणं हरीन् सुग्रीवमुख्यांस्तं स्नानेनोपनिमन्त्रय। स तु ताम्यति धर्मात्मा मम हतोः सुखोचित सुकुमारो मा बाहुर्भरतः सत्यसंश्रयः। तं विना कैकेयी पुत्रं भरतं धर्मचारिणं न मे स्नानं बहुमतं वस्त्राण्याभरणानि च। एतत् पश्य यथा क्षिप्रं प्रतिगच्छाम तां पुरीम् अयोध्यां गच्छतो ह्येष पन्तः परमदुर्गम। एवमुक्तस्तु काकुत्स्थं प्रत्युवाच विभीषण अह्ना त्वां प्रापयिष्यामि तां पुरीं पार्थिवात्मज। पुष्पकं नाम भद्रं ते विमानं सूर्यसन्निभं मम भ्रातुः कुबेरस्य रावणेन बलीयसा हृतं निर्जित्य सङ्ग्रामे कामं दिव्यमुत्तमं त्वदर्थं पालितं चेदं तिष्ठत्यतुलितयतुलक विक्रमम्। तदिदं मेघसङ्काशं विमानमिह तिष्ठति येन यास्यसि यानेन त्वमयोध्यां गतज्वर। अहं ते यद्यनुग्राह्यो यदि स्मरसि मे गुणान् वसतावहिदिह प्राज्ञ यदस्ति मयि सौहृदम्। लक्ष्मणेन सह भ्रात्रा वैदेह्या भार्यया सह अर्चितः सर्वकामैस्त्वं ततो राम गमिष्यसि। प्रीतियुक्तस्य विहितां ससैन्यः सुहृद्गण सत्क्रियां राममेतावत् गृहाणत्वम् अयोध्यताम् मयोध्यतां प्रणयात् बहुमानाश्च सौहार्देन च राघव। प्रसादयामि प्रेष्योऽहं न स्वलवाज्ञापयामि च ये खलवाज्ञापयामि च। एवमुक्तस्ततो रामः प्रत्युवाच विभीषणं रक्षसां वानराणां च सर्वेषामिव शृण्वतां। पूजितोऽस्मि त्वया वीर साचिव्येन परेण च सर्वात्मना च चेष्टाभिः सौहार्देन परेण च। न क्लवेतन्न कुर्यां ते वचनं राक्षसेश्वर। तं तु मे भ्रातरं द्रष्टुं भरतं त्वरते मनः। मां निवर्तयितुं योऽसौ चित्रकूटमुपागतः शिरसा चायतोप यस्य वचनं न कृतं मया। कौसल्यां च सुमित्रां च कैकेयीं च यशस्विनीं गुहं च सुहृदं चैव पौराजानापदैः सह अनुजानीहि मां सौम्य पूजितोऽस्मि विभीषण। मन्युर्न खलु कर्तव्यः सखे त्वां चानुमानये। उपस्थापय मे शीघ्रं विमानं राक्षसेश्वर कृतकार्यस्य मे वासः कथं स्यादिह सम्मतः। एवमुक्तस्तु रामेण राक्षसेन्द्रो विभीषणः विमानं मूर्य सङ्काशम् आजुहाव त्वरान्वितः। ततः काञ्चन चित्राङ्गं वैदूर्यमनिवेदिकं कूटागारैः परिक्षिप्तं सर्वतो रजतप्रभं पाण्डुराभिः पताकाभिः
ध्वजैश्च समलङ्कृतं काञ्चनं काञ्चनैर्हर्म्यैर् हेम पद्मविभूषितैः प्रकीर्णं किङ्किणीजालैर्मुक्तामणि गवाक्षकं घण्टाजालैः परिक्षिप्तं सर्वतो मधुरस्वनं तं मे ऋषिका शिखराकारं निर्मितं विश्वकर्मणा वृद्धद्भिर्भूपितं हर्म्यैर्युक्ता रजत शोभितैः तलैस्फटिकचित्रैर् वेदृत्यैश्च वरासनैः महारास्तरणोत्पेतैरुपपन्नं महाधनैः उपस्थितमनादृत्यं तद्विमानं मनोजवं निवेदयित्वा रामाय तस्थौ तत्र विभीषणः तत्पुष्पकं कामगमं विमानमुपस्थितं भूतरसन्निकाशम् दृष्ट्वा तदा विस्मयमाजगाम रामः स सौमित्रि रुदारसत्त्व इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे एकविंशत्यधिक शततमः सर्गः।